नमस्कार मित्राणि शुभसन्ध्या। अद्य वयं चर्चां कुर्मः मङ्गलाचरणविषये एव। तत्र बहूनामेव तद् निवेदनम् आसीत् यत् अग्रे साक्षात्कारः भवति, अतः साक्षात्कारे कीदृशाः प्रश्नाः भवन्ति, अतः तत्सम्बन्धीय एव अद्य चर्चां कुर्मः। साक्षात्कारे तु मङ्गलाचरणसम्पर्के तु अधिकाधिकप्रश्नाः पृच्छन्ति, अतः अद्य वयं मङ्गलाचरणविषये चर्चां कुर्मः। केवलं साक्षात्कार इति सन्दर्भे तद् आवश्यकता अस्ति इति न, टीजीटी परीक्षा मध्ये अपि आवश्यकता भवति, सीएचटी परीक्षा यत् काण्ट्राक्ट् हैस्कूल् टीचर् भवति तत्रापि आवश्यकं भवति, पुनश्च ओएसएसटीटी परीक्षासु अपि एतास् नाम मङ्गलाचरणेषु अपि प्रश्नाः भवन्ति, अतः तदर्थमपि अत्यन्तम् आवश्यकमस्ति। शिक्षाशास्त्री प्रवेशपरीक्षार्थमपि आवश्यकं भवति, सीटेट् निमित्तमपि आवश्यकं भवति। अतः सम्पूर्णरूपेण यदि पश्यामः टीजीटी परीक्षासु एतद् अत्यन्तं महत्त्वपूर्णं भवति। अतः मङ्गलाचरणानां विषये एव अद्य चर्चां कुर्मः। पुनश्च जानीमः किं नाम मङ्गलाचरणं, मङ्गलाचरणस्य आवश्यकता कुत्र भवति, एतेषु सर्वेषु विषयेषु चर्चां कुर्मः एव। यदि एतावत्पर्यन्तं भवन्तः अत्र नूतनाः सन्ति तर्हि चैनल् सब्स्क्रैब् कुर्वन्तु, इन्स्टाग्राम् मध्ये एव फालो कुर्वन्तु, ततः भवन्तः नियुक्तिसम्बन्धीयसूचनाः प्राप्स्यन्ति। टेलिग्राम् मध्ये प्रविशन्तु, टेलिग्राम्तः भवन्तः मङ्गलाचरणसम्पर्के यत्किमपि PDF अस्ति तदपि भवन्तः प्राप्स्यन्ति एव। तर्हि सत्रं सम्प्रति प्रारम्भं कुर्मः एव। प्रारम्भिकसमये पश्यन्तु, मङ्गलाचरणम् इति शब्दस्य अर्थः किं भवति। मङ्गला आचरणम् एतद् भवति मङ्गलाचरणं। सामान्यरूपेण यदि वयं पश्यामः, यत्किमपि कार्यक्रमः भवति, कार्यक्रमस्य पूर्वमेव, कार्यक्रमात् पूर्वं तत्र कश्चन आगच्छति, सभासञ्चालनं करोति, तस्मिन् समये स एकं गणेशवन्दनां करोति अथवा सरस्वतीवन्दनां करोति। यदि मातृभाषया अस्ति अथवा प्रादेशिककार्यक्रमः अस्ति तर्हि तत्रापि जगन्नाथस्य भवति, यदि यत्र प्रान्तानुगुणमपि भिन्नभिन्नवन्दना भवति एव, तदेव उच्यते मङ्गलाचरणं। पुनश्च भवन्तः यदि कार्ड् इत्यादिकं पश्यन्ति, यत् इन्वैटेशन् कार्ड् भवति विवाहव्रतादिनिमित्तं, तत्रापि भवन्तः उपरि भागे एकं मङ्गलगीतं पश्यन्ति एव। जगन्नाथस्य भवतु, गणेशस्य अधिकाधिकम् आगच्छति, वक्रतुण्डमहाकाय एवं अधिकं लोकेषु व्यवहारः अस्ति, तत्सर्वमेव मङ्गलाचरणं। तर्हि मङ्गलाचरणस्य व्यवहारः अस्माकं संस्कृतशास्त्रेण सह कीदृशमस्ति, एतस्मिन् विषयं प्रति चर्चां कुर्मः। भारतीयपरम्परां यदि वयं पश्यामः, भारतीयपरम्परानुसारं ग्रन्थेषु मङ्गलाचरणपरम्परा अधिकाधिका पश्यते, नाम दृश्यते। यदि भवन्तः संस्कृतस्य किमपि ग्रन्थं स्वीकुर्वन्तु, तत्र मङ्गलाचरणस्य एव प्रारम्भिकसमये एकं मङ्गलाचरणं भवति, अनन्तरमेव तस्य विषयस्य आरम्भः भवति एव। अतः तदेव उच्यते मङ्गलाचरणम्। अधिकाधिक अन्यभाषा, अन्यप्रदेशे अथवा अन्यदेशेषु रचनासु मङ्गलाचरणं न दृश्यते, किन्तु भारतीयपरम्परामध्ये मङ्गलाचरणपरम्परा अधिकाधिका दृश्यते एव। अस्माकं भारतीयानां चिन्तनम् एवं भवति, यदि कार्यस्य निर्विघ्नतानिमित्तं ईशवन्दना क्रियते। यत्किमपि वयं कार्यं कुर्मः, कार्यकरणात् पूर्वं यदि बहु कष्टदायकं कार्यमस्ति तर्हि तस्मिन् स्थाने वयं किं कुर्मः, न ईश्वरं स्मरामः। तद्वदेव यथा परीक्षा अस्ति, परीक्षायाः पूर्वं केचन किं कुर्वन्ति, परीक्षाकेन्द्रं प्रति गमनात् पूर्वं मन्दिरं गत्वा गच्छन्ति, तदेव अस्ति मङ्गलाचरणं। तत्र गत्वा देवं प्रणमन्त्यः, नाम इदानीम् अहम् उत्तीर्णं कारयतु इति भिन्ना अस्ति एव। किं वदति, भारतीयानां चिन्तनमस्ति यद् निर्विघ्नतया, तत्र विघ्नः न भवतु, विघ्नः इत्युक्ते समस्या, कार्यसमये समस्या न आगच्छतु, कार्यं निर्विघ्नरूपेण समाप्तिः भवतु, तदर्थं ते किं कुर्वन्ति, ईशवन्दनम् इत्युक्ते ईश्वरं वन्दनां कुर्वन्ति। कार्यस्य निर्विघ्नता परिसमाप्तिनिमित्तं मङ्गलम् आचरणं भवति एव। मङ्गलाचरणम् इति शब्दस्य अर्थं किं भवति, मङ्गलाय कृतम् आचरणं मङ्गलाचरणं। मङ्गल इत्युक्ते हितनिमित्तं, स्वस्य उत्तमं मङ्गलनिमित्तमेव कृतम् आचरणमेव उच्यते मङ्गलाचरणम् इति। मङ्गलाय, कस्यचित् मङ्गलाय अथवा उत्तम तस्य स्वास्थ्य उन्नतिनिमित्तम् अथवा उत्तम अङ्कान् आनेतुं यत्किमपि कुर्मः तदेव भवति मङ्गलाचरणम् इति। यद् पुस्तकं लिखामः, पुस्तकं निर्विघ्नतया समाप्तिः भवतु, तदर्थं वयं प्रारम्भिकसमये एकं मङ्गलाचरणं लिखामः, अर्थात् देवं स्मरामः एव। मङ्गं विघ्नं लुनाति इति मङ्गलाचरणं। मङ्गलं करोति, विघ्नं लुनाति, अर्थात् विघ्नं नाशं करोति। मङ्गलं करोति, विघ्नं नाशं यः करोति तदेव उच्यते मङ्गलाचरणम्। एतद्वयं भवति मङ्गलाचरणस्य परिभाषा। कदाचित् व्युत्पत्ति अथवा परिभाषा पृच्छति चेत् एवं वयं वक्तुं शक्नुमः एव। पृच्छति एव, अहं तु एतावत्पर्यन्तं भिन्नभिन्नस्थानेषु अपि साक्षात्कारं दत्तवान् एव, तत्रापि साक्षात्कारे अपि एतादृशप्रश्नाः एव पृच्छन्ति। एकं मङ्गलाचरणं वदतु, मङ्गलाचरण इति शब्दस्य अर्थः किम् अस्ति, एतत् सर्वं तत्र पृच्छन्ति एव। अतः मङ्गलाय कृतम् आचरणं मङ्गलाचरणं,
मंगम विघ्नं लुनाति इति मंगलाचरणम्। आस्तिकाः ये सन्ति ते भगवन्तं नाम कार्यात् पूर्वं भगवन्तं पूजयन्ति अर्चयन्ति पुनश्च प्रार्थनामपि कुर्वन्ति एव। पतंजलि मतानुसार मंगलाचरण इति शब्दस्य को अर्थः भवति मंगलादीनि। पतंजलि वदति मंगलाचरणं कुत्र भवेत्? मंगल आदीनि अर्थात मंगल आचरणं प्रारंभिकसमये करोतु, अर्थात ग्रंथं रचनां करोति प्रारंभिकसमये एकं मंगलाचरणं करोतु, अथवा कार्यस्य आरम्भं करोति, गृहस्य निर्माणं करोति, गृहनिर्माणस्य प्रारम्भे एकं पूजनं भवति, तदेव उच्यते मंगलाचरणम् इति। अर्थात मंगल आदीनि अर्थात गृहनिर्माणस्य आरम्भे अथवा ग्रन्थरचनास्य रचनायाः प्रारम्भे यत् भवति तदेव उच्यते प्रारम्भिकसमये मंगल आदीनि मंगलाचरणं। पुनश्च मंगलमध्यानि मध्ये अपि कर्तुं शक्नुमः, ग्रन्थरचनां कुर्मः मध्ये अपि वयं मङ्गलाचरणमपि कर्तुं शक्नुमः, तेन अपि अस्माकं कृते लाभः भवितुम् अर्हति। मंगल अन्तानि अर्थात् ग्रन्थस्य परिसमाप्तिसमये अपि मङ्गलाचरणम्, अन्ते अपि मङ्गलाचरणं भवति, अर्थात् निर्विघ्नतया मम कार्यं प्रारम्भं भवतु इति मङ्गलाचरणं, पुनश्च अन्ते निर्विघ्नतया मम कार्यं समाप्तम् अभवत् तदर्थमपि एकं मङ्गलाचरणं भवति। यथा गृहस्य पश्यन्तु, गृहस्य प्रारम्भिकसमये भूमिपूजनं भवति, तदेव भवति एव प्रारम्भिकमङ्गलाचरणम्। अन्ते पुनश्च गृहप्रतिष्ठा उत्सवः अथवा गृहप्रवेशः भवति, तद्भवति एव मङ्गल अन्तानि इति, अर्थात् अन्तिममङ्गलाचरणम् एव। अस्तु, एवं प्रकारेण मङ्गलाचरणं त्रिषु भागेषु अर्थात् मंगल आदीनि आरम्भे भवति, मध्ये भवति, पुनश्च अन्ते अपि भवति एव। ग्रन्थादौ ग्रन्थमध्ये ग्रन्थान्ते च मङ्गलाचरणं विधातव्यम् एवं प्रकारेण कथितम् अस्ति। किन्तु केवलम् अहं प्रारम्भिकसमये एव उक्तवान् मङ्गलाचरणं केवलमेव भारतीयपरम्परामध्ये दृश्यते, आङ्ग्लकवयः ग्रन्थारम्भे अपि न कुर्वन्ति, तथापि तेषां कथं भवति नाम ग्रन्थसमाप्ति, एतदपि चिन्तनीयविषयः। द्वितीयमपि अस्ति, एकाधिकवारं यदि भवन्तः मङ्गलाचरणं पश्यन्ति, कादम्बरीग्रन्थे एव एकाधिकवारं बाणभट्टः मङ्गलाचरणं करोति, तथापि तस्य काव्यं कथम् असमाप्तम् अभवत्, तस्य कथा तस्य रचना कथम् असमाप्तम् अभवत्, तदपि कदाचित् प्रश्नः आगच्छति। इत्युक्ते मङ्गलाचरणं कः करोति चेत् तेनैव तस्य कार्यस्य परिसमाप्ति निर्विघ्नतया भविष्यति इति निश्चितं नास्ति, अथवा कश्चन मङ्गलाचरणं न करोति तेनापि तस्य कार्य अथवा तस्य कार्यमध्ये एव विघ्नता आगमिष्यति, एतदपि निश्चितं नास्ति। अतः मङ्गलाचरणम् अस्माकं चिन्तनमस्ति, यदि मङ्गलाचरणं कृत्वा कार्यस्य प्रारम्भं कुर्मः तर्हि कार्यनिर्विघ्नतया समाप्तिः भवति इति। अस्तु, अग्रे पश्यामः। कदाचित् प्रश्नः आगच्छति एव, कः बहुवारं मङ्गलाचरणम् अकरोत् तथापि तस्य काव्यम् असम्पूर्णम् अभवत् इति। परवर्ती अस्ति, पश्यन्तु। आसीन्नमः क्रियावस्तुनिर्देशो प्रकारेण मङ्गलाचरणं त्रिविधम्। सामान्यरूपेण मङ्गलाचरणं त्रिविधं भवति, एतद् प्रश्नं पृच्छति मङ्गलाचरणसम्पर्के। भवति आशीर्वादात्मक, नमस्कारात्मक, पुनश्च वस्तुनिर्देशात्मक। एवं प्रकारेण मङ्गलाचरणं किं भवति, त्रिविधं। प्रश्नः भवति एव मङ्गलाचरणं कतिविधम् इत्युक्ते नमस्कारात्मक, आशीर्वादात्मक अथवा वस्तुनिर्देशात्मक, एवं प्रकारेण त्रिविधं भवति एव। यथा काव्य कविता इत्यादि समये तु एव यः लेखकः अस्ति सः तु आरम्भं करोति, किन्तु यदा नाटकः भवति तस्मिन् समये यः नान्दी भवति सः किं करोति, एव प्रारम्भिकसमये एव मङ्गलाचरणम् एव आचरति एव। मङ्गल इति शब्दस्य केचन पर्यायवाचकशब्दाः सन्ति, यथा भावुकं, भव्यं, कल्याणं, भाविकं, शुभं, क्षेमं, प्रशस्तं, भद्रं, स्वश्रेयसमं, शिवम्, अरिष्टं, कुशलं, रिष्टं, मन्दं, शस्त्रम्। एवं प्रकारेण इमे सर्वे भवन्ति एव मङ्गल इति शब्दस्य पर्यायवाचकशब्दः एव। मङ्गलम् आचरणं मङ्गलाचरणम् इति भवति एव। इदानीं प्रत्येकमङ्गलाचरणतः एकमेकम् उदाहरणं पश्यामः, अथवा संस्कृतसाहित्यग्रन्थेषु यत्र यत्र मङ्गलाचरणानि अपि सन्ति तेषां विषये अपि सामान्यरूपेण आलोचनं कुर्मः एव। अस्तु, ततः पूर्वम् उपनिषदकाले अपि मङ्गलाचरणम् आसीत्। यथा कठोपनिषदस्य मङ्गलाचरणम् अत्यन्तप्रसिद्धं भवति, सर्वत्र गृहीतः अपि भवति। किमस्ति पश्यन्तु। ॐ सहना वदतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्युषावहै ॐ शान्ति शान्ति शान्तिः। एतत् किमस्ति, कठोपनिषदस्य अस्ति, पुनश्च एतत् सर्वत्र ग्राह्यः अपि अस्ति, सर्वत्र अपि एतस्य मन्त्रस्य अपि गानं भवति। एतद् भवति कठोपनिषदस्य मङ्गलाचरणम् अस्ति, कठोपनिषदे अस्ति एतद् ॐ सहना वदतु इति। एतत् कदाचित् प्रश्नः भवितुमपि अर्हति एव, अत्र टङ्कणदोषः अपि सामान्यरूपेण भवति एव। अहं पूर्वमेव उक्तवान् मङ्गलाचरणं त्रिविधम् इति। प्रारम्भिकसमये पश्यन्तु, नमस्कारात्मकमङ्गलाचरणं किमस्ति। नमस्कारात्मकमङ्गलाचरणं वयं महाभारतात् द्रष्टुं शक्नुमः एव। महाभारतग्रन्थे तत् मङ्गलाचरणम् अस्ति। किं वदति, नारायणं नमस्कृत्य
नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यदा कदापि वयं किं कुर्मः, श्लोकानां गानं कुर्मः, तदा किञ्चित् स्वरेण गानं कुर्मः, तत्र छन्दविषये किञ्चित् ध्यानं दद्मः चेत् तेन बहु लाभः भवति। यः साक्षात्कारम् अपि स्वीकरोति सः अपि चिन्तयति यत् एषः किञ्चित् जानाति अथवा स्वरेण गायति, अनेन किञ्चित् लाभः अस्ति इति। अतः महाभारतस्य मङ्गलाचरणं कीदृशं मङ्गलाचरणम् इत्युक्ते नमस्कारात्मकमङ्गलाचरणं भवत्येव। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उद्धरेत्। कदाचित् प्रश्नः भवति अथवा एतदपि किञ्चित् स्मरणे संस्थाप्य गच्छन्तु। तत्र यदि पृच्छति चेत् मङ्गलाचरणं वदतु इति तर्हि महाभारतस्य मङ्गलाचरणं भवन्तः अपि वक्तुं शक्नुवन्ति एव। परवर्ती अस्ति नमस्कारात् परम् आशीर्वादात्मक इति। एतत् किञ्चित् पश्यन्तु। नमस्कारात्मकमङ्गलाचरणमिति कथं ज्ञास्यति, यत्र नमः इति शब्दस्य प्रयोगः भवति तत्र अधिकाधिक नमस्कारात्मकमङ्गलाचरणं भवत्येव। अग्रे पश्यामः आशीर्वादात्मकमङ्गलाचरणं कीदृशमस्ति। किं नाम आशीर्वादात्मकमङ्गलाचरणं? चाणक्यनीति भवन्तः जानन्ति। चाणक्यनीतिमध्ये यत् मङ्गलाचरणम् अस्ति तदेव भवति आशीर्वादात्मक। यथा प्रणम्य शिरसा विष्णुं त्रैलोक्याधिपतिं प्रभुं नानाशास्त्रम् उद्धृतं वक्ष्ये राजनीति समुच्चयम्। अर्थात् अत्र अर्थं प्रति न गच्छामि, अर्थं प्रति गच्छामि चेत् बहु कालः गच्छति एव। अत्र यदा चाणक्य स्वस्य अर्थशास्त्रस्य रचनां करोति, नीतिशास्त्रस्य रचनां कुर्वन्ति, तस्मिन् समये ते किं कुर्वन्ति, प्रणम्य शिरसा विष्णुं प्रणामं कुर्वन्ति, त्रैलोक्य अधिपति प्रभुं। त्रैलोक्य अधिपति इत्युक्ते नमस्कारं कुर्वन्ति, प्रणामं कुर्वन्ति। कं न त्रैलोक्याधिपति प्रभुं विष्णुं प्रणामं कुर्वन्ति। अर्थात् प्रणामं कृत्वा आशीर्वादस्य भिक्षां कुर्वन्ति। नानाशास्त्रमुद्धृतं वक्ष्ये राजनीति समुच्चयम्। अर्थात् अनेन मङ्गलाचरणेन नाम अत्र चाणक्यः नाम त्रैलोक्याधिपति विष्णुम् एव आशीर्वादकामनां कुर्वन्ति एव। अस्तु, अग्रे गच्छामः। परवर्ती चाणक्यनीतिमध्ये कीदृशमङ्गलाचरणम्? आशीर्वादात्मकमङ्गलाचरणं। पुनश्च महाभारते कीदृशात्मकमङ्गलाचरणं? नमस्कारात्मकमङ्गलाचरणं। परवर्ती अस्ति एव मेघदूतसम्पर्के। मेघदूतविषये तु एतावत् वयं पूर्वमेघ अस्माकं कक्षा तु गूगल् मीट् द्वारा चलति एव। यदा तत्र समाप्तं भवति अनन्तरमेव तत्सर्वमपि यूट्यूब् मध्ये वयं प्रेषयामः एव। अस्तु, पश्यन्तु मेघदूतम् इति अस्ति। मेघदूते यद् अस्ति मङ्गलाचरणं तद् वस्तुनिर्देशात्मकम् अस्ति। एतत् कदाचित् भवन्तः कन्फ्यूस् अपि भवितुम् अर्हन्ति, किं नाम वस्तुनिर्देशकः। यत्र नमः इति शब्दः आगच्छेत् तत्र नमस्कारात्मक इति वक्तुं शक्नुमः। यत्र आशीर्वादस्य कामनां करोति तत्र आशीर्वादात्मकमङ्गलाचरणं। तर्हि वस्तुनिर्देशात्मकमङ्गलाचरणं कीदृशम्? अत्र लेखकः किं करोति, साक्षात् प्रारम्भे एव ग्रन्थस्य आरम्भे एव किं करोति, साक्षात् विषयवस्तुमध्ये प्रवेशं करोति। विषयवस्तुमध्ये यः अस्ति, नायकः अस्ति अथवा नायिका अस्ति, यः कोऽपि अस्ति तस्यैव गुणगानं करोति। तदेव उच्यते वस्तुनिर्देशात्मकमङ्गलाचरणम् इति। मेघदूते यत् मङ्गलाचरणमस्ति तत् पश्यन्तु। प्रथमश्लोके एव अस्ति। स्वरेण भवन्तः अभ्यासं कर्तुम् अर्हन्ति। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमर्तः शापेन अस्तं गमितमहिमा वर्षभोग्येण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धश्छायातरसु वसतिं रामगिर्याश्रमेषु। मम स्वरं प्रति न गच्छन्तु, मम स्वरः तथा सम्यक् नास्ति। यदा यत्र गूगल् मीट् कक्षा भवति तत्रापि एवं चलति एव, अन्ये सर्वे सम्यक्तया गायन्ति। अतः स्वरं प्रति न गच्छन्तु। यतिपादः कुत्र भवति तदेव पश्यन्तु। यतोहि मेघदूतं केन छन्देन रचितम् अस्ति, केन छन्दसा रचितं भवति, नाम मन्दक्रान्तछन्दस्य नियमः भवति एव। प्रत्येकपङ्क्तिमध्ये 17 वर्णाः भवन्ति। अतः 4 कश्चित् का। अतः प्रथमे एव अत्र का मध्ये प्रथम यतिपादः भवति। पुनश्च अन्ता वीरः 1 2 3 4 गुरुणा एवं प्रकारेण अत्र एतावत् पर्यन्तम् आगच्छन्ति एव। अनन्तरं स्वाधिकारात् प्रमर्तः 1 2 3 4 5 6 7 स्वाधिकारात् प्रमर्तः अन्तिमे आगच्छति। इत्युक्ते 4 6 7 एवं प्रकारेण तस्य नियमः अस्ति। तद्वदेव शापेन अस्तं गमितमहिमा। शापेन अस्तं एकं शब्दं भवति। गमितमहिमा द्वितीय नाम द्वितीय फेज् मध्ये आगच्छति। 6 वर्णाः अत्र सन्ति।
वर्षभोगेण भर्तु। यत्र पुनश्च पश्यन्तु सप्तवर्णाः सन्ति एव, अतः मन्दाक्रान्त छन्दसा नाम नियमः किम् अस्ति इत्युक्ते 4 6 7 एवं प्रकारेण तस्य नियमः एव भवति एव। अस्तु, परवर्ती पश्यामः, कादम्बरी विषये पश्यामः। कादम्बरी विषये तु बहुत्र चर्चा भवति, यतोहि कादम्बरी मध्ये अधिकाधिकमङ्गलाचरणानां प्रयोगः अस्ति। तथापि किमर्थं बाणभट्टः तस्य ग्रन्थस्य रचनां समापयितुं न शक्तवान् एव। पश्यन्तु, कादम्बरी इत्यस्य लेखकः भवति बाणभट्टः, अत्र विधा भवति कथा। मङ्गलाचरणम् इति पश्यामः चेत् अत्र नमस्कारात्मकमङ्गलाचरणं भवति एव। छन्दः वंशस्थः छन्दः। पुनश्च यदि पश्यामः अत्र मङ्गलाचरणे केशं केभ्यः नमः भवति इति उत्तरं भवति ब्रह्मा विष्णु शिव एतेषां सर्वेषां कृते परं ब्रह्ममेव प्रार्थनां भवति एव। पश्यतु, कादम्बरी मध्ये किम् अस्ति, रजजूसे जन्मनि सत्त्ववृत्तये स्थितौ प्रजानां प्रलये तमस्पृशे अजाय सर्गस्थिति प्रजानां प्रलये तमस्पृशे अजाय सर्गस्थितीनां सहैव हेतवे त्रयिमायाय त्रिगुणात्मने नमः। अत्र त्रिगुणात्मक ब्रह्मदेवस्य परं ब्रह्मस्य एव अत्र स्तुतिः भवति। नमः इति शब्दः अस्ति, प्रारम्भिकसमये एव उक्तवान्, नमः इति शब्दः यदि आगच्छति यत्र तत्र भवन्तः नमस्कारात्मक इति वक्तुं शक्नुवन्ति। अतः नमः इति अस्ति, नमस्कारात्मकमङ्गलाचरणम् अस्ति। बहुत्र पृच्छति अपि, शुकोपनिषदः अस्ति तत्रापि पृच्छति कादम्बरी इत्यस्य मङ्गलाचरणं किम् अस्ति अथवा कीदृशं मङ्गलाचरणम् अस्ति। परवर्ती समये अस्ति नीतिशतकम् इति। नीतिशतकं भर्तृहरिः कृतं भवति एव। अत्र पश्यामः चेत् मुक्त एकं काव्यम् अस्ति, अत्रापि मङ्गलाचरणं नमस्कारात्मकः भवति। छन्दः अनुष्टुप् अस्ति, देवता परं ब्रह्म भवति एव। अत्र सम्पूर्णं पश्यन्तु मङ्गलाचरणं किम् अस्ति। दिक्कालादवञ्चिना चिन्मात्रामूर्तये स्वानुभूत्येकमानाय नमः शान्त्याय तेजसे। अत्रापि तद्वदेव नमस्कारात्मकमङ्गलाचरणम् अस्ति। अहं पूर्वमेव उक्तवान्, नमः इति शब्दः यत्र सम्भवति अथवा आगच्छति तत्र भवन्तः नमस्कारात्मक इति वक्तुं शक्नुवन्ति एव। अत्र ब्रह्मदेवस्य एव नमस्कारः भवति, अनुष्टुप् छन्दसा विरचितम् अस्ति। अत्र पुनश्च नीतिशतकम् यदि पश्यन्ति अत्र अनुप्रास स्वभावभक्ति अलङ्काराणामपि अधिकाधिकप्रयोगः भवति एव। परवर्ती समये उत्तररामचरितमपि भवति, भवभूते कृतिः अस्ति, एकं नाटकम् अस्ति। अत्र मङ्गलाचरणमपि नमस्कारात्मकः अस्ति, अनुष्टुप् छन्दसा अपि रचितम् अस्ति। अत्र वाग्देवी सरस्वती पुनश्च पूर्वमपि ये कवयः सन्ति तेषां कृते एव नमस्कारः भवति। पश्यन्तु, ईदं कविभ्यो पूर्वेभ्यो नमो वाक् प्रशास्महे विन्देम देवतां वाचम् अनृत आत्मनः। एतदपि नमस्कारात्मकः अस्ति, नमः इति पदम् आगच्छति। पुनरेकवारं पश्यन्तु, इदं कविभ्यो पूर्वेभ्यो नमो वाकं प्रशास्महे विन्देम देवतां वाचम् अमृताम् आत्मनः। अर्थात् अत्र पूर्वोभ्यो ये कवयः सन्ति तेषां कृते नमस्कारः भवति। पुनश्च नमो वाक् प्रशास्महे इत्युक्ते सरस्वतीदेवीं वाग्देवीं या भवति सरस्वतीदेवीम् अपि नमस्कारः भवति। अत्र नाटकम् अस्ति, अतः नान्दी अत्र मङ्गलाचरणस्य गानं करोति एव। अग्रे पश्यामः, परवर्ती अभिज्ञानशाकुन्तलम् अस्ति, प्रसिद्धम् अस्ति। अभिज्ञानशाकुन्तलं नाटकविषये बहुत्र पृच्छति, प्रश्नः अपि आगच्छति एव। पश्यन्तु, लेखकः अत्र कालिदासः अस्ति, नाटकम् एकम् अस्ति, जानन्ति सर्वे। अत्रापि आशीर्वादात्मकमङ्गलाचरणम् अस्ति। छन्दः भवति सर्गधरा छन्दसि अस्ति एव। अत्र अष्टमूर्ति शिवविषये एव अत्र अधिकाधिकवर्णनम् अस्ति एव। अभिज्ञानशाकुन्तलं पश्यन्तु, अत्र मङ्गलाचरणं तु जानन्ति प्रायः, सर्वेषां मुखस्थमपि भवति। स्वर इत्यादि विषये अधिकं न पश्यन्तु। या सृष्टि सृष्टाद्य वहति विधियुतं या हर्वि या च होत्री वेद्वे कालं विदितः श्रुतिविषया गुणः या स्थिति व्याप्तं विश्वम्। अत्र स्वरम् अधिकम् अहं न पश्यामि, छन्दसा अपि न करोमि, अहं न सामान्यरूपेण करोमि। यामाहु सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तुतिभिरुवतौ भरताभीष्ट अभिरिसः। अत्र अभिज्ञानशाकुन्तलस्य एव एतद् मङ्गलाचरणं भवति। एतदपि आशीर्वादात्मकमङ्गलाचरणम् अस्ति। अद्य वयम् एतावत्पर्यन्तं नाम भिन्नभिन्नमङ्गलाचरणां विषये एव चर्चां कुर्मः। मङ्गलाचरणं तु साक्षात्कारक्षेत्रे अवश्यं पृच्छति एकं मङ्गलाचरणं।
अतः दीर्घकायं मङ्गलाचरणं न स्वीकृत्य लघु लघु मङ्गलाचरणं स्वीकुर्वन्ति एव। नैषधीयचरितस्य पश्यन्तु, अत्रापि तद्वदेव वस्तुनिर्देशात्मकमङ्गलाचरणम् अस्ति। अत्र साक्षात् नायकनलस्य एव कथारूपमेव मङ्गलं कामनमेव आरम्भं भवति। रूपकालङ्कारः अस्ति। निपीयस्य क्षतिरक्षिणः कथा तथा इन्द्रिय कथा तथा दीयन्ते न बुधास्तुधामपि नलः स्थितच्छाया त्रिकित्रमण्डलः स राशिराशिन् हंसः मुहुज्ज्वलः। अत्र साक्षात् एव यः नायकः अत्र नलः अस्ति तस्य एव मङ्गलकामनां कृत्वा एव अत्र आरम्भः भवति। अतः एतद् भवति वस्तुनिर्देशात्मकं मङ्गलाचरणं। यस्मिन् मङ्गलाचरणे कस्यचित् अपि देवस्य नाम न भवति, कस्यचित् आराधना न भवति, नमः इति शब्दस्य प्रयोगः न भवति, तत्रैव वस्तुनिर्देशात्मकः इति वक्तुं शक्नुमः। एतदेव अद्यतन आसीत्। यत्र मङ्गलचरणानां विषये एव वयं चर्चां कृतवन्तः। सत्रं कथम् आसीत् निश्चयेन वदन्तु। यदि सम्यक् आसीत् तर्हि अन्ये साकमपि एतद् अग्रे सारयन्तु। मिलामः मित्राणि पुनः आगामिसत्रे। तत्र पञ्चमहाकाव्यानां विषये एव चर्चाम् आरम्भं कुर्मः। स्वतन्त्रसत्रम् अस्ति, यतोहि पञ्चमहाकाव्यमपि एकः प्रमुखविषयः कदाचित् भवति। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः।